सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृक्षमोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्ते स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते। रोगानशेषानपहंसि तुष्टा तुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। अम्मे नारायण देवी नारायण लक्ष्मी नारायण भद्रे नारायण। उत्तमचरितं पञ्चमोऽध्याय देवीदूतसंवाद। ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपते त्रैलोक्यं यज्ञभागाश्च हृदा मदबलाश्रयात् तावेव सूर्यदां तद्वदधिकारं दधैन्दवं कौबेरमधयाम्यं च चक्रादेवरुणस्य च तावेव पवनर्धिं च चक्रदुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृदाधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं सस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः भवदां नाशयिष्यामि तत्क्षणात् परमापदः। इति कृत्वा मदिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रदुष्टुभुः। देवाऊचु नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणदास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रणदावृद्ध्यै सिद्ध्यै कूर्मै नमो नमः। नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः। अधिसौम्यादिरौद्रायै नदास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः।
या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानामखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः। चिदिरूपेण या कृष्णमेतद्वाप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापतः। या साम्प्रतं चोद्धतदैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या जस्मृदा तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तोये जाह्नव्या नृपनन्दन। सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र शरीरकोशतच्चास्याः समुद्भूता ब्रवीचिवा। स्तोत्रं ममेतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यत्तस्याः पार्वत्या निसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनर्गतायां तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृदाश्रया। तदोऽम्बिकाम्बरं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः। ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलं। नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर। स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्त्युषा साधु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे। ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः। विमानं हंससंयुक्तमेतत्तिष्ठति ते गणे रत्नभूतमिहानीतं
यदासीद्वेदसोद्भुतं विमानं हंससंयुक्तमेतत्तिष्ठति ते गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं निधिरेश महापद्म समानीतोद्धनीश्वरात् किञ्जल्किनीं ददौ चाब्धर्मालामम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्राभितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापते मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया कृता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातय वह्निश्चाभिददौ तुभ्यमग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येदि वजः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा भजनात् मम यथा चाभ्येदि सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां ददप्राह श्लक्ष्णं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिदाखिलदैत्यारिः स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च कृतं देवेन्द्रवाहनं क्षीरोदमथनोद्भूतम् अश्वरत्नं ममामरैः उच्चैश्रवससज्ञं तत् प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यदो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गि रत्नभूतासि वै यथ परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्दस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृश किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुर मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रद त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनस्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तधुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवा गमिष्यसि देव्योवाच एवमेतद्बली शुम्भो निशुम्भश्चादिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स त्वं गच्छ मयैवोक्तं यदेतत्सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोति यत् इति मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे
ദേവീമാഹാത്മ്യേ ദേവീദൂതസംവാദോ നാമ പഞ്ചമോऽധ്യായः षष्ठोऽध्यायः धूम्रलोचनवध ऋषिरुवाच इत्याकर्ण्यवचो देव्याः स दूतोऽमर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तराद तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्तदः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशु त्वं स्वसैन्यपरिवारित तामानय बलाद्दुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चिद्यदि वोत्तिष्ठते पर स हन्तव्योऽमरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचन वृतषष्ट्या सहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैक्ष्यति ततो बलान्नयाम्यद्य केशाकर्षणविह्वलां। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृत बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचन हुङ्कारेणैव तं भस्म सा चकाराम्बिकात्ततः अथ क्रुद्धं महासैन्यमसुराणां दधाम्बिका ववर्षः सायकैर्तिष्णैस्तदा शक्तिपरश्वधैः तदोद्धुतः सडः कोपात् कृत्वा नादं सुभैरवं पपादासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाद्धरेणान्यान् जघानसमहासुरान् केषाञ्चित् पाडयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पवौ च रुधिरं कोष्ठादन्येषां धुदकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनादिकोपिनः श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं जक्षैदं कृष्णं देवी केसरिणा तद जुगोपदैत्याधिपति शुम्भस्प्रस्फुरिदाधर आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छद गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वा संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामधाम्बिकाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये धूम्रलोचनवधो नाम षष्ठोऽध्यायः। सप्तमोऽध्यायः चण्डमुण्डासुरवध ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता यैरभ्युद्यदायुधाः ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महदि काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तदान्ये तत्समीपकाः ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्यावतनं मषीवर्णमभूत्तदा भृगुडीकुटिलात्तस्या ललाटफलगाद्धृतं काळीकराळवदना विनिष्क्रान्तासि पाशिनी विचित्रखड्वाङ्गधरा नरमाला विभूषणा दीपी चर्मपरिधाना शुष्कमांसादिभैरवा अधिविस्तारवदना जिह्वा ललनभीषणा
निमग्ना रक्तनयना नादा पूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षेद तद्बलं पार्ष्णिग्राहाङ्कुशग्राही योधखण्डासमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैर्चर्वयन्त्यधिभैरवम् एकं जग्राहकेशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमबोधयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षयच्चान्यानन्यांश्चाताडयत् तथा असिना निहताः केचित् खड्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोऽभिदुद्राव तां काळीमधिभीषणां चरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः चादयामास चक्रैश्च मुण्डक्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखं बहुर्यदार्कबिम्बानि सुबहूनि घनोदरं तदो जहासातिरुषा भीमं भैरवनादिनी काली कराळवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावदे गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्चिनत अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमप्यपादयद्भूमौ स खड्गाभिहतं दृशा हदशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ तदो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावच यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये चण्डमुण्डासुरवधो नाम सप्तमोऽध्यायः। अष्टमोऽध्याय रक्तबीजवध। ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षैदेष्वसुरेश्वरः ततः कोपपराधीनचेदा शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुराशीतिर्निर्यान्तु स्वबलैर्वृथाः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकादौहृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपति शुम्भो भैरवशासन निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्दं चण्डिका दृष्ट्वा तत्सैन्यमधिभीषणं जास्वनैः पूरयामास धरणी गगनान्तरं ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् धनुर्जा सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तन्निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तदा काली सरोषैः परिवारिताः
एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विताः। ब्रह्मेश गुहविष्णूनां तथैवेन्द्रस्य शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः। यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्चक्तिरसुरान् योद्धुमाययौ। हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयादा ब्रह्मणः शक्तिर्ब्रह्माणी सा विधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी। तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्त्याभ्युपाययौ। यज्ञवाराहमतुलं रूपं या बिभ्रदो हरेः शक्तिः साप्याययौ तत्र वाराही बिभ्रदी तनुं। नारसिंही नृसिंहस्य बिभ्रदी सदृशं वपु प्राप्ता तत्र स्तडाक्षेप क्षिप्तनक्षत्रसंहतिः। भद्रहस्ता तथैवैत्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा। ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिकां। ततो देवी शरीरात्तु विनिष्क्रान्तादिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी। सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः। ब्रूहि शुम्भं निशुम्भं च दानवावधिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः। त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुज यूयं प्रयादपातालं यदि जीवितुमिच्छथ। बलावले पादथ चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्चिवाः पिशितेन वा। यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता। देवी श्रुत्वा वचो देव्याः शर्वाख्यातं महासुराः अमर्षा पूरिता जङ्मुर्यतः कात्यायनी स्थिता। तदप्रथममेवाग्रे शरशक्तिवृष्टिभिः पवर्षुरुद्धतामर्षास्तां देवीममरारय। सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयाद्मादधनुर्मुक्तैर्महेषुभिः। तस्याग्रदस्तथा काली शूलपादविदारितान् खड्वाङ्गबोधितांश्चान्यान् कुर्वती व्यजरत्तदा। कमण्डलुजलाक्षेपहतवीर्यान् हतौजसा ब्रह्माणी चाकरोच्चत्रून् येन येन स्म धावति। माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारी तथा शक्त्यादिकोपना। ऐन्द्री कुलिशपातेन शतशो दैत्यदानवाः पेदुर्विदारिदा भूमौ रुधिरौघप्रवर्षिणः। तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसा पाराहमूर्त्या नवदंश्चक्रेण च विदारिता। नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही चजाराजो नादापूर्णदिगम्बरा। चण्डाट्टहास्यैरसुराः शिवदूत्यभिदूषिताः पेदुर्विदारिता भूमौ तांश्चक्खादाधसा तदा। इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्टाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः। पलायनपरान् दृष्टा दैत्यान् मातृगणार्धितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः। रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यास्तत्प्रमाणो महासुरः। युधे स गदापाणिरिन्द्रशक्त्या महासुरः। ततश्चैद्री स्ववज्रेण रिक्तबीजमदाटयत्
कुलिशेन हदस्याशु बहुशुस्रावशोणितं समुत्तस्तुस्तदो योद्धास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दव तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चाभियुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपादादिभीषणम् पुनश्च वज्रपातेन क्षदमस्य शिरो यदा ववाहरक्तं पुरुषास्तदो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणापि जघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चाभिगदया दैत्यः सर्वा एवाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुर तस्या हदस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौ गस्थेन सञ्चदशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत्तदो देवा भयमाजङ्मुरुत्तमं तान्विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णा वदनं कुरु मच्चस्त्रपादसम्भूतान् रक्तबिन्दून्महासुरान् रक्तबिन्दोः प्रदिच्यत्वं वक्त्रेणानेन वेगिता मच्चस्त्रपादसम्भूतान् रक्तबिन्दून्महासुरान् रक्तबिन्दो प्रदीच्यत्वं वक्त्रेणानेन वेगिता भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यक्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पश्यन्ति चापरे इत्युक्त्वा तां तदो देवी शूलेनाभिजघानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं तदो सा वा जघानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापादोल्पिकामपि तस्या हदस्य देहात्तु बहुशुस्रावशोणितं यदस्तदस्तद्वक्त्रेण चामुण्डा सम्प्रदीच्छति मुखे समुद्गदायेस्या रक्तपातान् महासुराः तांश्चक्कादाध चामुण्डा पवौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिरिष्टिभिः जघानरक्तबीजं तं चामुण्डापीदशोणितं सपपातमहीपृष्ठे शस्त्रसंघः समाहत नीरक्तश्च महीपाल रक्तबीजो महासुर तदस्ते हर्षमधुलमवापुस्त्रिदशा नृप हदे मातृगणस्तस्मिन् ननर्ता शृङ्मदोद्धत इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये रक्तबीजवधो नाम अष्टमोऽध्यायः। श्रीमहादेव्यै नमः।